इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। भारतेन संयुक्तराष्ट्रे युक्रेन रूस संकटस्य मिलित्वा समाधानाय अध्यर्थना कृता। एयर इंडिया अद्य प्रारभ्य युक्रेनाय विमान सेवां प्रारभत। उत्तरप्रदेशे विधानसभा निर्वाचनानां चतुर्थ चरणे श्वः भावि निर्वाचनानां नव जनपदानां एकोनषष्टिः विधानसभा क्षेत्रेष् मतदानस्य सर्वाः सज्जाः सन्ति पूर्णाः। केन्द्रसर्वकारेण सिख फॉर जस्टिस इत्यनेन सम्बद्धानां तन्त्रांशानां वेबफलकानां च पिविधानस्य आदेशः प्रदत्तः। राष्ट्रव्यापि सूच्यौषध अभियानान्तर्गतं साम्प्रतं यावत् 83.75 लाख कोटि संख्याकानि कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः प्रशान्त हिन्द क्षेत्रस्य सुरक्षायै यूरोपीय संघस्य योगदान रूपिण्याः प्रतिबद्धतायाः स्वागतम् अकरोत्। अपि च भारतात् अफगानिस्तानाय 10,000 टनमितं गोधूम चूर्णं स्वीकृत्य प्रथमं दलं अटारी वाघा सीमद्वारा अद्य प्रातिष्ठत। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीम् अपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। औषधम् अपि सावधानता अपि। अथ वार्ताः विस्तरेण। भारतेन युक्रेन रूस संकटस्य परस्परं स्वीकार्य समाधाने बलं प्रदत्तम्। सर्वे पक्षाः संयमेन कार्यं कुर्युः। संयुक्तराष्ट्र सुरक्षा परिषदः आपात सत्रस्य अवधौ भारतेन रूसेन सम्बद्धायां युक्रेन सीमायाम् उत्पन्न संकटे चिन्ता व्यक्ता। इदं सम्मेलनं युक्रेन अमेरिका ब्रिटेनैः समं मिलित्वा आहूतमासीत्। संयुक्तराष्ट्रे भारतस्य स्थायी प्रतिनिधिः टीएस तिरुमूर्तिः उक्तवान् यत् अस्मिन् काले संयमित रचनात्मक राजनैतिक प्रयासानाम् आवश्यकता वर्तते। तेनोक्तं यत् सर्वैः पक्षैः अन्ताराष्ट्रिय शान्तेः सुरक्षायाः च हितेषु संकटोत्पादक पदक्रमेभ्यः दूरे स्थातव्यम्। श्रीतिरुमूर्तिः उक्तवान् यत् भारतीय नागरिकाणां सुरक्षा अस्मिन् समये देशस्य प्राथमिकता अस्ति। संयुक्तराष्ट्र सुरक्षा परिषदः आपात सम्मेलनम् रूसस्य राष्ट्रपतिना व्लादिमीर पुतिनेन डोनेत्स्काय लुहान्स्काय च स्वतन्त्र क्षेत्र रूपेण मान्यता प्रदानस्य घोषणानन्तरम् आहूतम्। भारतस्य प्रायः 20,000 विद्यार्थिनः नागरिकाश्च युक्रेने विद्यन्ते। भारतं स्वनागरिकान् प्रत्यानेतुं प्रयत्नं करोति। युक्रेनात् भारतीयान् आनेतुं एयर इण्डियायाः विमानम् अद्य प्रातः नवदिल्लीतः कीव अन्ताराष्ट्रिय वायुस्थानकं प्रति प्रस्थितम्। युक्रेने भारतीय दूतावासः उक्तवान् यत् वर्तमानस्थितेः अनिश्चितताः विलोक्य अतिरिक्त विमान सेवानाम् अपि व्यवस्था क्रियते। दूतावासः एकस्मिन् परामर्शे अवोचत् यत् अस्य मासस्य 25 दिनांके तथा च 27 दिनांके दिल्लीतः कीवं प्रति विमान सेवाः संचालिताः भविष्यन्ति। उत्तरप्रदेशे विधानसभा निर्वाचनानां चतुर्थ चरणे श्वः भावि निर्वाचनानां नव जनपदानां एकोनषष्टिः विधानसभा क्षेत्रेष् मतदानस्य सर्वाः सज्जाः सन्ति पूर्णाः। अस्मिन् चरणे श्वः नव जनपदानां एकोनषष्टि विधानसभा क्षेत्रेष् मतदानं भविष्यति। एतेष् अनुसूचित जातेः कृते 16 आसनानि अपि सम्मिलितानि सन्ति। एतेषु जनपदेषु पीलीभीत लखीमपुर खीरी सीतापुर लखनऊ हरदोई उन्नाव रायबरेली फतेहपुर बांदा प्रभृतीनि जनपदानि सन्ति। तृतीय चरणे उत्तरप्रदेशस्य 16 जनपदानां 59 आसनेषु प्रतिशतं 61%तः अधिकं मतदानं जातम् आसीत्। पंचम चरणाय प्रचारः सजवं प्रवर्तते। राजनैतिक दलैः उत्तरप्रदेशे अग्रिम चरणाय तथा च मणिपुरे चरणद्वये भावि निर्वाचनानां कृते
अपि प्रचारः प्रारब्धः अस्ति। विभिन्न राजनैतिक दलानां नेतारः प्रचाराभियाने लग्नाः सन्ति। अस्मिन् चरणे सप्तविंशे दिनांके उत्तरप्रदेश विधानसभायाः एकषष्ट्यासनेषु मतदानं भविष्यति। मणिपुर विधानसभा निर्वाचनानां प्रथमे चरणे षड्जनपदानां अष्टत्रिंशदासनेषु अष्टाविंशे दिनांके मतदानं भविष्यति। कोविड प्रकरणेषु अपचितिं विलोक्य निर्वाचन आयोगेन निर्वाचन प्रचारस्य प्रावधानेषु च्युतिः प्रदत्ता अस्ति। राजनैतिक दलानि प्रत्याशिनश्च प्रातः षड्वादनतः रात्रौ दशवादनं यावत् प्रचारं कर्तुं शक्नुवन्ति। प्रचारस्य अवधौ राज्य आपदा प्रबन्धन प्राधिकरणस्य कोविड दिशानिर्देशानां पालनं करणीयं भविष्यति। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमन्त्री डॉ सुब्रह्मण्यन जयशंकरः प्रशान्त हिन्द क्षेत्रस्य सुरक्षायै यूरोपीय संघस्य योगदान रूपिण्याः प्रतिबद्धतायाः स्वागतम् अकरोत्। पैरिस नगरे प्रशान्त क्षेत्रीय विषयमालक्ष्य यूरोपीय संघस्य मन्त्रिस्तरीय पटलस्य औद्घाटनिके सत्रे स्वीये वक्तव्य प्रदानावसरे असौ प्रत्यपादयत् यत् प्रशान्त क्षेत्रीयं शान्ति सुरक्षापरं वातावरणं ऐषमः शताब्दीकं साकारं कर्तुं महत्सहाय्यकरं सेत्स्यति। डॉ जयशंकरः सबलं प्रत्यपादयत् यत् सामूहिक प्रयासाः महासागरान् शान्तिपूर्णान् मुक्तान् सुरक्षिताञ्च स्थापयितुं शक्यन्ते। सममेव एतत् संसाधनानां संरक्षणाय एतस्य स्वच्छतायै च योगदानं कर्तुं शक्नुवन्ति। विदेशमन्त्री सबलं संचेतयत् यत् हिन्द प्रशान्त क्षेत्रे यानि राष्ट्राणि सम्मुखीक्रियन्ते तानि यूरोपं प्रत्यपि गमनं करिष्यन्ति। केन्द्र सर्वकारेण विदेशे स्थितानां पंजाब पॉलिटिक्स टीवी इत्यस्य तन्त्रांशानां सामाजिक संवाद तन्त्राणां च पिधानाय आदेशः प्रदत्तः अस्ति। सूचना प्रसारण मन्त्रालयः ज्ञापितवान् यत् पंजाब पॉलिटिक्स टीवी इत्यस्य प्रतिबन्धितेन सिक्स फॉर जस्टिस इति संघटनेन समं निकटवर्तिनः सम्बन्धाः सन्ति। गुप्त सूत्रैः सूचना प्राप्ता अस्ति यत् एषः दूरदर्शन समवायः राज्य विधानसभा निर्वाचनावधौ सार्वजनिक व्यवस्थां नाशयितुं प्राविधिक तन्त्राणां प्रयोगं कुर्वन्नासीत्। मन्त्रालयेन पंजाब पॉलिटिक्स टीवी इत्यस्य प्राविधिक सामाजिक स्रोतसां पिधानाय सूचना प्रौद्योगिकी विनियमान्तर्गतम् आपात अधिकाराणाम् उपयोगः कृतः आसीत्। मन्त्रालयेन ज्ञापितं यत् प्रतिबन्धित तन्त्रांशेषु वेब फलकेषु प्राविधिक समाज पटलेषु साम्प्रदायिक एकतायाः नाशनाय तथा च पृथक्करणं वर्धापयितुं सामग्री आसीत्, या हि देशस्य एकतायै अखण्डतायै तथा च राज्यस्य सुरक्षायै च घातिका वर्तते। पञ्चविंशति शत मीट्रिक टनमितं पञ्चाशत् भारवाहक युतं प्रथमं दलं भारतात् अफगानिस्तानं प्रति प्रतिष्ठितम्। सहाय्य राशि युतं दलमिदं अमृतसर अटारी वाघा सीमस्थले सैन्य प्रदर्शन समये विदेश सचिवः हर्षवर्धन श्रृंगलाः अफगानिस्थानीयः राजदूतः फारीद मामुनजई विश्व फूड कार्यक्रमस्य भारते प्रतिनिधिः स्थानीय निदेशकश्च विशाओ पराजुली इत्येतेषाम् उपस्थितौ गमनानुमतिं प्राप्तवत्। अयं सहाय्य राशिः अफगानिस्थानस्य जनसामान्यं प्रति सहाय्ययुतां भारतीय प्रतिबद्धतां दृढयति। आगामी कतिपय दिवसेषु अफगानिस्तानाय इतोप्यधिकं खाद्यपूर्तिपरं मानवीय सहाय्यं प्रेषयितुं सम्भाव्यते। आकाशवाण्याः विशेष साक्षात्कारे विश्व खाद्य कार्यक्रमस्य भारतीयः प्रतिनिधिः स्थानीय निदेशकश्च विशौ पराजुली अवदत् यत् भारत पाकिस्तानयोः अधिकारिणाम् अद्य च विश्व खाद्य कार्यक्रमस्य प्रतिनिधीनां उपस्थितौ अटारी वाघा सीमस्थलात् सहाय्यस्य अस्य प्रथमं दलं औपचारिकरूपेण प्रेष्यते। इति वार्ताः।